वेदमाता गायत्री ज्येष्ठमासस्य दशम्यां तिथौ जाता एषा वेदमाता अपि कथ्यते यतो हि सर्वेषां वेदानां उत्पत्तिः गायत्रीतः एव अभवत् एका जनश्रुतिः अस्ति यत् एकं वारं भगवान् ब्रह्मा यज्ञं कुर्वन् आसीत् तत्र तेन सह तस्य पत्नी सरस्वती न आसीत् किन्तु यज्ञे पुरुषेण सह स्त्री अपि आवश्यकी अन्यथा यज्ञस्य फलं पूर्णं न प्राप्यते अतः ब्रह्मदेवः तदा तत्र उपस्थितया गायत्र्या सह विवाहं कृतवान् तदा आरभ्य गायत्री ब्रह्मदेवस्य द्वितीया पत्नी अपि कथ्यते गायत्री माता आरम्भे देवपर्यन्तम् एव सीमिता आसीत् किन्तु ऋषि विश्वामित्रस्य कठोरेण तपसा गायत्री सर्वसाधारणेभ्यः सुलभा अभवत् गायत्री विद्या अस्ति एषा विज्ञानस्य स्वरूपम् अस्ति गायत्री मन्त्रः चतुर्वेदानां सारः इति उच्यते आधुनिकभारते गायत्री विद्यायाः प्रचारः आचार्येण श्रीरामशर्मणा कृतम् सः अखिलविश्वगायत्रीपरिवारस्य निर्माणं कृत्वा युगनिर्माणस्य कृते अद्भुतं प्रयत्नं कृतवान् अद्यापि गायत्रीपरिवारः स्वसप्त आन्दोलनमाध्यमेन गायत्रीविद्यायाः प्रचारं सम्पूर्णे विश्वे बहु सम्यक् रूपेण करोति।